हरि ओम श्री गुरुभ्यो नमः। श्री सीतालक्ष्मणभरतशत्रुघ्नहनुमत्समेत श्रीरामचन्द्रस्वामिने नमो नमः। श्रीमद्वाल्मीकिरामायणं सुन्दरकाण्डं त्रयोविंशः सर्गः। राक्षसी प्रेरणम्। इत्युक्त्वा मैथिलीं राजा रावणाशत्रुरावणः सन्दिश्य च ततः सर्वा राक्षसीर्निर्जगामः। निष्क्रान्ते राक्षसेन्द्रेदो पुनरन्तःपुरं गते राक्षस्यो भीमरूपास्ताः सीतां समभिदद्रुः। ततः सीतामुपागम्य राक्षस्या क्रोधमूर्च्छिताः परं परुषया वाचा वैदेहीमिदमब्रुवन्। पौलस्त्यस्य वरिष्ठस्य रावणस्य महात्मनः दशग्रीवस्य भार्या त्वं सीते न बहुमान्यसे। ततस्तेकजडा नाम राक्षसी वाक्यमब्रवीत् आमन्त्र्य क्रोधतां राक्षी सीतां करतलोदरीं। प्रजापतीनां षण्णां चतुर्थो यप्रजापतिः मानसो ब्रह्मणः पुत्रः पुलस्त्य इति विश्रुतः। पुलस्तस्य तु चेदस्वी महर्षेर्मानससुतः नाम्ना स विश्रवा नाम प्रजापतिसमप्रभः। तस्य पुत्रो विशालाक्षी रावण शत्रुरावणः। तस्य त्वं राक्षसेन्द्रस्य भार्या भवितुमर्हसि। मयोक्तं चारु सर्वाङ्गी वाक्यं किं नानुमन्यसे। ततो हरिजडा नाम राक्षसी वाक्यमब्रवीत् विवर्त्य नयने कोवन् मार्जारसदृशे क्षणा। येन देवास्त्रयस्त्रिंशा देवराजश्च निर्जिताः तस्य त्वं राक्षसेन्द्रस्य भार्या भवितुमर्हसि। ततस्तु प्रखशा नाम राक्षसी क्रोधमूर्च्छिता भर्सयन्ती तथा घोरम् इदं वचनमब्रवीत्। वीर्योऽसिक्तस्य शूरस्य सङ्ग्रामेषु निवर्तिनः बलिनो वीर्ययुक्तस्य भार्या त्वं किं न लप्स्यसे। प्रियां बहुमदां भार्यां त्यक्त्वा राजा महाबलः सर्वासां च महाभागां त्वामुपैषति रावणः। समृद्धं श्रीसहस्रेण नानारत्नोपशोभितम् अन्तःपुरं संसृज्य त्वामुपैषति रावणः। अन्या तु विकटा नाम राक्षसी वाक्यमब्रवीत्। असकृत् देवता युद्धे नागगन्धर्वदानवाः निर्जिता समरे येन स ते पार्श्वमुपागतः। तस्य सर्वसमृद्धस्य रावणस्य महात्मनः किमद्य राक्षसेन्द्रस्य भार्या त्वं नेच्छसेथ मे। ततस्तु दुर्मुखी नाम राक्षसी वाक्यमब्रवीत्। यस्य सूर्यो न तपति बीडो यस्य च मारुतः न वादि स्मयात्तापाङ्गे किं त्वं तस्य न तिष्ठसि। पुष्पवृष्टिं च तरवो मुमुचूरस्य वैभयात् शैलाश्च शुभ्रो पानीयं जलदाश्च यथेच्छति। तस्य नैऋतुराजस्य राजराजस्य भामिनी किं त्वं न पुरुषे बुद्धिं भार्या ते रावणस्य हि। साधु ते तत्त्वतो देवी कथितं साधु भामिनी गृहाण सुस्मिते वाक्यम् अन्यथा न भविष्यति। इति श्रीमद्रामायणे सुन्दरकाण्डे त्रयोविंशः सर्गः। हरे राम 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 हरे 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 कृष्ण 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 हरे हरे। सर्वं श्रीकृष्णार्पणमस्तु।